ॐ श्रीपरमात्मने नमः अथ षष्ठोऽध्यायः श्री आत्मसंयमयोगः श्रीभगवानुवाच अनाश्रितः कर्मफलम् कार्यकर्म कौती सन्यासी चोगी च चा। न चाक्रिय यम सन्यासमिति जो गौ बिदि पांडव न्यसन्यस्तक योगी भवति कश्चन आरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव क्षमःकारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्म सर्वसङ्कल्पसन्न्यासी जोगारुढस्तदुच्यते उद्धरेदात्मनात्मानम् नात्मानमवसादयेत् बह्यात्मनो बन्धुः आत्मै बरिपुरात् मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे भरतेत्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्म काञ्चनः स्रहिन्मित्रायुदासीन मध्यस्थ देश्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी जुञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयतचित्तात्मा ग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिर स्थिरमासनमात्मनः नात्युत्सृतं चैलाजिन कुशोतरम तत्रेकाग्र मन कृत्वा जत चित्तेन्द्रिय युञ्जात् योगमात्म विशुद्धये तमं काय शिरोग्रीवं संप्रेक्ष्यनासिकाग्रम स्वम दिशाबलोकयन प्रशांतात्मा विगत भी ब्रह्मचारी व्रते स्थित मन चुन्जन सदात्मानं मानम योगिनियत मानसः सांतिन निर्बाध परमाम मतसंस्थाम दिगचति नात्यस नातस तो नचाति चाति स्वप्नशीलस्य जाग्रतो नैव चार जुना जुक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नाबबोधस्य योगो भवति दुःखहा जदा विनियतं चित्तं आत्मन्नेवा प्रतिष्ठितते निष्प्रय सर्वकामेभ्य युक्त इति तदा यथा दीपो निवातस्थः व्यंगते सो उपमा योगिनो यतचित्तस्य झुञ्ज जुन्जा, झुञ्जतो योगमात्मनः परमते चित्तं निरुद्धै योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति

यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तौ विद्या दुःखसंयोगवियोगै योगसंज्ञनिश्चयेन युक्तव्यः योगो निर्विन्नचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वा न शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरतम् परमे शनैः शनैरुपरमेद् बोद्ध्याधृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतद् आत्मन्येव वशन्नयेत् प्रशान्तमनसं हीनम् योगिनं सुखमुत्तमम् उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम् जुञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखे न ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते

प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि संयोगी मयि वर्तते आत्मोपं येन सर्वत्र समं पश्यति योऽर्जुन सुखौ वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो यै योगस्त्वया प्रोक्तः सम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण रमाथिबलभद्वृढम् तस्याहन्निग्रहं मन्ये वायोरिवसु दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दोर्निग्रहञ्चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंशयात्मना युग दुस्प्राप इति मे मति पश्चात्मना तु यतता यो बाप्तो मुपायत अर्जुन उवाच अयति श्रद्धयो पेतह यो योगा चलित मानस कांगतिं कृष्ण गच्छति कच्चिनो भय चिन्नाभ्रमि बमस्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणवति एतन्मे संशयम् कृष्ण चेत् तु मरहस्य शेषतः द्वदन्य संशयस्य नः उपपद्यते श्रीभगवानुवाच पार्थनयि देहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् शाश्वती समाह शाश्वतीची श्रीमतांगे जो ग्रष्टिजा अथवा योगिना कुल धीमता धी दुर्लभतर लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् जतते च ततो भूयः संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव रियते याबशु पिशा यिग्न्या सूरपिजो गस्या सब्द ब्रह्मा तिबर्तते प्रायत्ना ज्ञातमानस्तु जुगी समसुधकिल ततो याति परांगति तपस्सिभ्योधिको योगी ज्ञानेभ्योपि मतोधिकः कर्मेभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समेयुक्ततमो युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म योगशास्त्रे श्री कृष्णर्जुन संवाद आत्म संयम योगो नाम ष्ट